ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वैदिकीं प्रक्रियां पठन्तः स्मः। अत्र अष्टमस्य अध्यायस्य अस्माकं क्रमे प्रथमः तत्र पाठः सम्पन्नतां गतपाठः। अस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः। प्रसमुपोदः पादपूरणे येषां केषां प्रसम उप उद् एतेषां द्वित्वं भवति, द्वे भवतः पादपूरणार्थे गम्यमाने। प्रप्रयायमग्निः संसमिद्युवसे, ततः तत्र उपोपमे परामृशा किन्नो दुदुहर्षसे, इमानि उदाहरणानि द्वित्वसहितानि तत्र दृष्टानि। ततः अग्रे सूत्रं पठितं छन्दसीरः इति। इवर्णान्तात् रेफान्ताच्च परस्य मतोर्मस्य वः स्यात् इति तत्र सूत्रस्य अर्थः दृष्टः। हरिवते, हर्यश्वाय, हरिवते इति उदाहरणं पठितं। गीर्वान् इति च उदाहरणान्तरं तत्र दृष्टम्। ततः अग्रिमं सूत्रं पठितम् अनोनुटु इति। अन्नन्तात् मतोः नुट् स्यात् इति अर्थः। अक्षण्वन्तः, कर्णवन्तः, अस्थन्वन्तं यदनस्था, तर्हि अत्र उदाहरणद्वयम् अक्षण्वन्तः कर्णवन्तः इति उदाहरणद्वयम् अत्र अस्माभिः पठितम्। ततः अग्रे सूत्रं पठितं नाद्घस्य, नान्तात् परस्य घस्य नुट् स्यादिति शेषः। सुपथिन्तरः एतदुदाहरणम्। अत्र वार्तिकं पठितं भूरिदाम्नस्तुड्वाच्यः भूरिदावत्तरो जनः इति उदाहरणं दृष्टं। ततः अग्रिमं वार्तिकमत्र पठितम् ईद्रथिनः। रथिन इत्येतस्य नलोपानन्तरम् ईदादेशः भवति। रथीतरः, रथीतमं रथीनाम् इति उदाहरणं तत्र दृष्टं। ततः अग्रे सूत्रम् अस्माभिः पठितं नसत्तनिषत्तानुत्तप्रतूर्तसूर्तगूर्तानि छन्दसि इति। नसत्तादयः शब्दाः अत्र निपातिताः। किं निपातितमिति चेत् तत्रैव उक्तं सदेर्नैपूर्वान् निपूर्वाच्च निष्ठायान् नत्वा भावः निपात्यते। नसत्तमञ्जसा, नसत्तम् अञ्जसा, नसत्तम् इति उदाहरणं साधितं। ततः निषत्तमस्य चरतः असन्नं निषण्णमिति प्राप्ते, नाम अन्यथा लोके यथा भवति तथा वेदे अपि प्राप्तं, परन्तु विशेषेण अत्र निपातनं सूत्रकारेण कृतम्। ततः प्रतूर्तमिति त्वरतेः तुर्वीत्यस्य वा, सूर्तमिति सृ इत्यस्य, गूर्तमिति गूरी इत्यस्य, इमानि अत्र अस्माभिः निपातनानि दृष्टानि। ततः अग्रे सूत्रं पठितम् अम्नरूधरवरित्युभयथा छन्दसि इति। अत्र अम्नस्, ऊधस्, अवस् एतेषां एतेषां यः सकारः वर्तते तस्य ऋत्वमपि भवति, रत्वमपि भवति, उभयथापि भवति इति कृत्वा उभयथा इति सूत्रे एव उक्तं। सूत्रकारेण तत्र अर्थः उक्तः रुर्वा रेफो वा, अम्न एव, अम्नरेव, ऊध एव, ऊधरेव, अव एव, अवरेव, इमानि उदाहरणानि दृष्टानि। तदनन्तरं सूत्रं पठितं भुवश्च महाव्याहृतेः। कः अर्थः? अर्थात् भुवस् इति यः शब्दः महाव्याहृत्यर्थे प्रयुज्यते तस्य अपि
ऋत्वं रत्वञ्च इत्येतदुभयं विकल्पेन भवति इति। समीचीनं। भुव इति एकः प्रयोगः, भुवरिति इति च अपरः प्रयोगः अत्र साधितः। ततः सूत्रं पठितम् ओमभ्यादाने इति। अस्य अर्थः दृष्टः। ओम शब्दस्य प्लुतः स्यात् आरम्भे। ओम अग्निमीळे पुरोहितम् इति तत्र उदाहरणं दृष्टम्। अभ्यादानम् अत्र आरम्भः इति भवति। ततः तत्र पृष्टम् अभ्यादाने किम् ओम् इत्येकाक्षरम्। अयं लौकिकः प्रयोगः, गीतादिषु प्रयुज्यते इति कृत्वा प्रकृते प्लुतः न भवति। ततः अग्रे सूत्रम् अस्माभिः पठितं ये यज्ञकर्मणि। ये इत्येतस्य प्लुतः भवति यज्ञकर्मार्थे गम्यमाने। ये यजामहे इति पठितं। यज्ञे एव अयं विषयः। यज्ञकर्मार्थः यत्र नास्ति तत्र अयं विषयः न भवति। तत्र तु सामान्येन प्रयुज्यते ये यजामहे इति। समीचीनम्। इति एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। भुव इति। भुव इत्येतत् अव्ययम् अन्तरिक्षवाची महाव्याहृतिः। ओम अभ्यादानमारम्भः तदाह आरम्भ इति। अत्र प्लुतश्रुत्या अचपरिभाषोपस्थानात् अच एव प्लुतः। मकारस्त्वर्धमात्रः इति समुदायः अध्यर्थतुर्यमात्रः। नाम ओम् इत्यत्र मात्रात्मकः तत्र स्वरः अथवा सार्धत्रिमात्रात्मकम् अस्तित्वं, मात्रागतम् अस्तित्वम् ओम् इति शब्दस्य एवं प्लुतविधानानन्तरेण विधानेन ज्ञातव्यमिति व्याख्यातुः अयमभिप्रायः। अधिकस्पष्टतायै अस्माभिः नागेशः अपि अत्र दृष्टः। तेन तु स्पष्टतया उक्तं मकारस्त्वर्धमात्र इति अर्धचतुर्थमात्रोऽयम् इति। नाम चतुर्थी या मात्रा भवति तस्याम् अर्धमात्रा न्यूना क्रियते चेत् तावत् परिमाणम् ओम् इति प्लुतसहितस्य अक्षरस्य भवति इति भावः। समीचीनम्। इति ततः किमुक्तवान्? समुदायः सम्पद्यते। ततः उक्तवान् व्याख्याता ये इत्येतस्य यज्ञकर्मणि प्लुतो भवति इत्येतावत् पर्यन्तं वयं व्याख्याञ्च पठितवन्तः। अयम् अस्मत्क्रमे वैदिकी या प्रक्रिया एषा वर्तते, अस्याः अष्टमस्य अध्यायस्य प्रथमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे वैदिकप्रक्रियायाः अस्याः तत्र द्वितीयः पाठः अस्माकं क्रमे अष्टमस्य अध्यायस्य अस्य आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना वयं पठामः। व्याख्यायां सूत्रं प्रति इङ्गितं कृतं प्रणवः इत्युक्तं। मूले पश्यामश्चेत् सूत्रं भवति प्रणवष्टेः इति। तदिदं ये यज्ञकर्मणि इति सूत्रसमनन्तरमेव सूत्रं भवति अष्टाध्याय्यां, तदत्र पठ्यते। तत्र व्याख्याता कथयति यज्ञकर्मणि इति वर्तते। यज्ञकर्मणि इत्येतस्य आवर्तनं प्रकृते भवति इति भावः। तत्र ये यज्ञकर्मणि इति सूत्रं यत् पठितं खलु, ततः अस्य अनुवर्तनं। ततः वाक्यस्य टेः प्लुतोदात्तः इत्यतः वाक्यस्य उदात्तः इत्यनयोः च पदयोः अनुवर्तनमत्र विज्ञेयम्। कः सूत्रार्थः इति चेत् मूले साक्षात् सूत्रार्थः कृतः वर्तते।
यज्ञकर्मणि टेः ओम् इत्यादेशः स्यात्। पश्यन्तु, विशिष्टा व्यवस्था अस्ति वैदिकी। यज्ञकर्म यदा क्रियमाणं भवति तत्र टेः ओम् इति आदेशः भवति। व्याख्याता अपि तदैव कथयन्नस्ति यज्ञकर्मणि टेः प्रणवादेशः स्यात् तदाह यज्ञकर्मणि इत्यादि। उदाहरणं पश्यामः। तत्र मन्त्रांशः दृश्यते। उदाहरणत्वेन अपान् रेतांसि जिन्वतोम् इति। अत्र वयं पश्यन्तः स्मः जीवन्तोम् इति। तर्हि प्रकृते अपान् रेतांसि जीवन्ति इति भवति। किं कथयति व्याख्याता पश्यामः। जीविः प्रीणनार्थः लटः तिप् लट् इति वा कृतवान्, लटः इति विसर्गः वा स्थापनीयः। लटस्तिप् टेः प्रणवादेशः, नाम टेः प्रणव इति आदेशः भवति। सम्यक्। तर्हि प्रकृते जीवन्ति इति वस्तुतः क्रियापदं भवति, परन्तु तत्र टिभागः कः? अचोन्त्यादिटि इति शास्त्रेण प्रकृते टिभागः भवति इ इति। अतः अस्य स्थाने ओम् इति आदेशः भवति। अस्य अचोन्त्यादिटि इत्यनेन इ इत्यस्य स्थाने ओम् इति भवति। अतः अपान् रेतांसि जीवन्तो यज्ञकर्मप्रसङ्गः अयम्। अतः टेः किं? हलन्ते अन्यस्य मा भूत् इति। व्याख्याता कथयति टेः किमिति। वाक्यस्य टेः इत्यतः टेः इत्यनुवर्तमाने पुनष्टेर्ग्रहणं किमर्थमिति प्रश्नः। असतिः टी ग्रहणे अलोन्त्यस्य इति वचनात् टेः यः अन्त्यः अल् तस्य औकारः स्यात्। औकारः नाम ओम् इति स्यात्, एवं खलु। तस्मात् सर्वादेशार्थं टी ग्रहणं हलन्ते अन्त्यस्य मा भूत्, नाम हलन्ते अन्त्यस्य न भवति। अजन्ते विशेषाभावात् हलन्ते इत्युक्तं, नाम अजन्ते तु अन्त्यस्य एव भवति, परन्तु हलन्ते तत्र अन्त्यस्य हल् वर्णस्य यथा न स्यात् तदर्थं प्रकृते टेः इति ग्रहणं कृतं वर्तते। परन्तु तादृशं किं वाक्यं किमुदाहरणं भवितुमर्हति इति तु अत्र न प्रदर्शितवान् एषः। टेः किमिति वदति चेत् हलन्ते अन्त्यस्य मा भूत् इति चेत् तर्हि तादृशमेकम् उदाहरणमपि आनीय, यद्यपि यत्किमपि वयम् उदाहरणं यज्ञकर्मसम्बद्धं वाक्यमादाय स्वीकर्तुं शक्नुयामः, परन्तु यदि ददाति स्म तर्हि इतोपि सौकर्यं भवति स्म इति भावः। भवतु नाम इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पश्यामः। अग्रे सूत्रं भवति तत्र व्याख्यातापि इङ्गितं व्याख्यातापि समग्रं सूत्रं पठन् अस्ति। मूले पश्यामश्चेत् याज्यान्ताः, क्वचित् याज्यान्तः इति पाठः दृश्यते। वस्तुतः व्याख्यात्रा अत एव याज्यान्तः इति उच्यमानं वर्तते। वस्तुतः तत्र याज्यान्ताः इति मम सविधे यत् पुस्तकमस्ति तस्मिन् दृश्यमानं वर्तते। अतः एकवचनान्ततया मया पाठभेदः अपि दृश्यमानः वर्तते, परन्तु प्रकृते तु तत्र बहुवचनान्ततया मम सविधे पाठः अवलोक्यमानः अस्ति। भवतु बहुवचनान्तं वा एकवचनान्तं वा पश्यामः। एकवचनान्ततया एव पाठं स्वीकुर्मः, यतः अन्यत्र स्थलेषु अपि एकवचनान्ततया पाठः दृश्यमानः अस्ति। आम्, तत्र याज्यान्तः इति एकवचनान्ततया स्वीकर्तव्यं चेत् प्रथमाविभक्तेः एकवचनमेव अत्र ग्राह्यं। ततः तत्र याज्ञानाम् अन्तः याज्ञन्तः इति षष्ठी तत्पुरुषसमासः अत्र कर्तव्यः। वाक्यस्य टेः प्लुत उदात्तः इत्यतः वाक्यस्य उदात्तः इति अनुवर्तते। ये यज्ञकर्मणि इत्यतः यज्ञकर्मणि इत्यनुवर्तते। पदस्य अधिकारे च वयं स्मः एव।
कसूत्रार्थः व्याख्याता इङ्गितं करोति ये याज्या मन्त्रा इति। तत्र मूले पठनीयं ये याज्याः मन्त्राः तेषाम् अन्त्यस्य टेः प्लुतः यज्ञकर्मणि, नाम टेः प्लुतः भवति कर्मप्रसङ्गे गम्यमाने अथवा यज्ञकर्मणि तावदेव। व्याख्याता कथयति याज्याकाण्डे पठ्यन्ते ये मन्त्राः याज्ञानुवाक्या किमस्ति याज्ञानुवाक्याकाण्डमिति। ओहो तथा वा, पुनः पठामि। याज्ञाकाण्डे पठ्यन्ते ये मन्त्राः याज्ञानुवाक्याकाण्डम् इति समाख्याते प्रकरणे ये मन्त्राः इत्यर्थः। एवं खलु, तत्र याज्ञानुवाक्याकाण्डम् एकं वर्तते। क्व मैत्रायणी संहिता काचित् वर्तते। तत्र श्रौतकर्मसु यैः मन्त्रैः आहुतिदानं क्रियते तेषां याज्या इति व्यवहारः भवति। भिन्नानां संहितानां याज्यमन्त्राः अपि भिन्नाः भवन्ति। मैत्रायणी संहितायाम् एकत्रैव याज्यमन्त्राः भवन्ति। एतेषामेव याज्यानुवाक्याकाण्डम् इत्यपि व्यवहारः वर्तते इति व्याख्याता कथयन् अस्ति इति अभिप्रायः तस्य वर्तते। तेषामिति मूले उक्तं खलु, तेषामिति व्याख्याता कथयति मन्त्राणाम् इत्यर्थः। तासामिति पाठे तासां याज्यानां। सम्यक्, यदि एवं रीत्या पाठः क्वापि दृश्यमानः अस्ति तर्हि एवं रीत्या द्रष्टव्यं। ततः इह इदम् अन्तग्रहणं टेः इत्यस्य निवर्तकं वा स्याद् विशेषणं वा। आद्यचान्ते आद्यञ्च अन्ते आद्य इति पाठभेदः द्रष्टव्यः। विशेषिते अजन्तायाः एव याज्यायाः प्लुतः स्यात्। पक्षान्तरे त्वन्तग्रहणम् अनर्थकं टेः अन्तत्व अव्यभिचारात् इति अभिप्रायेणाः अन्तः किमिति। अस्तु, प्रत्युदाहरणसम्बद्धः अयं विचारः अग्रे आरभ्यमाणः वर्तते, परन्तु वयं ततः पूर्वं तत्र उदाहरणं पश्यामः। तत्र उक्तं जिह्वामग्ने चकृषे हव्यवाहाम् इत्यस्ति। याज्यमन्त्राणां वाक्यसमुदायविशेषः अयं वर्तते। अत्र हव्यवाहम् इत्यत्र अम् इति यः वर्तते खलु, तत्र याज्यान्तः इति सूत्रेण टेः प्लुतविधानं क्रियते। सम्यक्। तत्र प्लुतस्य कथनाय हव्यवाहं वस्तुतः शब्दः, परन्तु हकारात् परतः तत्र आकारः इव दृश्यते। तत् प्लुतस्य कथनाय एव दीर्घस्य आकारस्य तत्र प्रयोगः कृतः वर्तते, यद्यपि सः स्वरः प्लुतः एव। तत्र ह्रस्वः अकारः वा दीर्घो वा अकारः नास्ति। प्लुतकथनाय तादृशस्वरविन्यासविशेषः अत्र कृतः वर्तते इति अत्र भ्रमः न प्राप्तव्यः इति कश्चन विशेषः अत्र भवति। आम्, इदानीं प्रत्युदाहरणविषये व्याख्यात्रा या अवतरणिका अत्र उपनिबद्धा वर्तते तां सकृत् इतोपि पठित्वा अग्रे गच्छामः। किमुक्तवान्? इह इदम् अन्तग्रहणं टेः इत्यस्य निवर्तकं वा स्यात् विशेषणं वा स्यात्। नाम टेः इत्यस्य निवर्तकं भवेत् अथवा विशेषणं स्यात्। आद्ये चान्ते विशेषिते, आद्ये इत्येव स्यात् इति भाति। पाठः यः नष्टः वर्तते। एतत् अन्ते इत्यत्र सप्तमी दर्शनात् तथा अनुमीयते। आद्ये चान्ते विशेषिते अजन्तायाः एव याज्यायाः प्लुतः स्यात्। अतः निवर्तकं वा स्यात् विशेषणं वा स्यात् इति मन्तव्यमिति भावः। पक्षान्तरे तु अन्तग्रहणम् अनर्थकं टेः अन्तत्व अव्यभिचारात् इति अभिप्रायेणाः अन्तः किम्? मूले पृच्छति खलु, अन्तः किम्? याज्ञानां ऋचां वाक्यसमुदायरूपाणां प्रतिवाक्यं टेः स्यात्।
सर्वान्तस्य चेष्यते एवं किल। नाम ये याज्ञामन्त्राः वर्तन्ते तेषु तत्र यानि वाक्यानि सन्ति तत्र अन्त्यवाक्ये विद्यमानः यः टिभागः टिसंज्ञा यस्य वर्तते तस्य प्लुतः स्यात्। यदि प्रकृते अन्तग्रहणं न स्यात् तर्हि याज्ञा तत्र स्पष्टमुक्तं पश्यन्तु, याज्ञानां ऋचां वाक्यसमुदायरूपणं, नाम तत्र बहूनि वाक्यानि सन्ति, वाक्यानां समुदायः एव तत्र वर्तते। तर्हि प्रतिवाक्यमपि टेः प्लुतविधानं तत्र स्यात् तन्मा भूत् इति एतदर्थमेव प्रकृते टेः नाम अन्त इति ग्रहणं सूत्रे कृतं वर्तते इति भावः। एतावता विवेचनेन स्पष्टं भवति यत् याज्ञान्तः इति एकत्वमेव वरं, याज्ञान्ताः इति यत् बहुवचनत्वेन पाठः दृश्यते तत्र नास्ति किञ्चन स्वारस्यं। व्याख्याता कथयति इतरेपि विदिताभिप्राय इत्यर्थः, इतरोपि विदिताभिप्रायः अभिप्रायः आह याज्ञानां ऋचामिति। अग्रे स्पष्टीकरणं च कुर्वन् अस्ति, पठामः। याज्ञानां ऋचः काश्चिद् वाक्यसमुदायरूपाः, तत्र यावन्ति वाक्यानि तेषां सर्वेषां टेः प्लुतः प्राप्नोति स च अन्तस्य एव इष्यते, तदर्थमन्तग्रहणमिति भावः। नाम याज्ञामन्त्रसमूहे यत् अन्त्यं वाक्यं वर्तते तत्रैव अन्ते टेः तत्र प्लुतविधानं स्यात् नान्यत्र इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमसूत्रं तु अयं ग्रन्थकारः नाम व्याख्याता त्यक्तवान् अस्ति। ग्रन्थे सूत्रं यद् वर्तते तद्वयम् अधुना पठामः। आम्, तत्र सूत्रम् अग्रिमं भवति। ब्रूहि प्रेष्य श्रौषड्वौषडावहानामादेः इति। अस्य कः अर्थः? आदौ तु पदच्छेदः द्रष्टव्यः। कः पदच्छेदः अत्र युक्तः इति पश्यामः। इति चेत् अत्र ब्रूहि प्रैष्य श्रौषड्वौषडवहानाम् इति षष्ठीविभक्तेः बहुवचनान्तं प्रथमं पदं भवति। ततः आदेः इत्यपि षष्ठी एव, परन्तु प्रथमाविभक्तेः एकवचनान्तं भवति। अत्र विग्रहः ब्रूहिश्च प्रेष्यश्च श्रौषट् च वौषट् च आवहश्च। ब्रूहि प्रेष्य श्रौषड् वौषडावहाः तेषां। ब्रूहि प्रेष्य श्रौषड् वौषडवहानाम् एवं विग्रहः द्रष्टव्यः। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। वाक्यस्य टेः प्लुतोदात्तः इत्यतः प्लुतः उदात्तः इत्येतत् पदद्वयम् अनुवर्तते। ये यज्ञकर्मणि इत्यतः यज्ञकर्मणि इत्यनुवर्तते। पदस्य इति अधिकारे च वयं स्मः। तत्र किं कथयति मूले तद्द्रष्टव्यम्। येषाम् आदेः प्लुतः यज्ञकर्मणि इति। एवं किल। तर्हि येषां केषां ब्रूहि इत्यादयः ये वर्तन्ते ते खलु ब्रूहि प्रेष्य श्रौषड् वौषट् आवह एते पञ्च एते सन्ति। अग्नये अनुब्रूहि इत्यस्ति, अस्ति खलु। अस्माभिः इदम् उदाहरणं तत्र प्रेष्यब्रुवोर्हविषो देवतासम्प्रदान इत्यत्रापि पठितं खलु। छागस्य वपायाः मेधसः प्रेष्य छागस्य वपायाः मेधसः अनुब्रूहि इति। अतः प्रकृते एतेषां तत्र
आदेः तर्हि आदेः नाम आदिः स्वरः तत्र ग्राह्यः। आदेः स्वरस्य तत्र प्लुतविधानं भवति। तर्हि अग्नये अनुब्रूहि, अनुब्रूहि इत्यत्रापि यः ब्रूहि इति अस्ति निर्दिश्यमानस्येव आदेशाः भवन्ति। कदाचित् अनुब्रूहि इति पदे अ इत्येतस्य प्लुतः तु न शङ्कनीयः। अनुब्रूहि इत्यत्र ब्रू इत्यत्र यः ऊकारः वर्तते तस्य एव प्लुतविधानमत्र अवगन्तव्यम्। प्रेष्य इत्यस्य उदाहरणं पश्यामः। अग्नये गोमयानि प्रेष्य, अत्रापि प्रेष्य इत्यस्य आदिः यः वर्तते एकारः तस्य प्लुतविधानं भवति। सम्यक्। ततः अस्तु शौषट्, शौषट् इति शब्दे अपि तस्य आद्यस्य औ इत्येतस्य प्लुतविधानं भवति। वौषड् इति अस्ति, अग्रे पश्यन्तु। सोमस्याग्ने वीहि वौषट्, व्रीहि इति स्यात्, वीहि इति प्रायः लेखनदोषः। सोमस्याग्ने व्रीहि व्रीहि वौषट् इति उदाहरणम्। अग्रिमशब्दः आवः अग्निमावः, तर्हि अत्रापि आ इति यः वर्तते तस्य प्लुतविधानं भवति आवः। समीचीनम्। इति अयम् अत्र विशेषः भवति। अस्तु, अग्रिमं सूत्रं गच्छामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। अग्नीत् प्रेषणे परस्य च इति। तत्र अग्नीधः प्रेषणम् अग्नीत् प्रेषणं, तस्मिन् अग्नीत् प्रेषणे सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र षष्ठी समासः, षष्ठी तत्पुरुषसमासश्च प्रकृते भवति। समीचीनं। ततः परस्य इति षष्ठ्यन्तं भवति, च इति अव्ययपदं भवति। प्रकृते तत्र ब्रूहि प्रेष्य षौषड् वौषडा क्षन्तव्यः, ब्रूहि प्रेष्य षौषड् वौषडावहानामादेः इत्यतः आदेः इत्यनुवर्तते। वाक्यस्य टेः प्लुत उदात्तः इत्यतः प्लुतः उदात्तः इत्यनुवर्तते। ये यज्ञकर्मणि इत्यतः यज्ञकर्मणि इति च अनुवर्तते। पदस्य इति अधिकारे च वयं स्मः। किं कथयति मूले? अग्नीधः प्रेषणे, अग्नीध् इति शब्दः भवति तत्र धकारान्तः। अग्नीधः प्रेषणे आदेः प्लुतः तस्मात् परस्य च। उक्तं खलु, अग्नीत् प्रेषणे परस्य च आदेः इति अनुवर्तते खलु। नाम आदेः स्वरस्य आदेः अचः तु प्लुतः भविष्यत्येव, परन्तु तस्मात् परतः विद्यमानस्यापि अचः प्लुतः अत्र भवति इति भावः। समीचीनं। तदिदमत्र अवधेयम्। ततः व्याख्याता किं कथयति इति पश्यामः। अग्नीधः प्रेषणम् अग्नीत् प्रेषणं तदाह अग्नीधः प्रेषणे इति। सम्यक्। उदाहरणम् ओषावय इति अस्ति। अतः तत्र ओ इत्येतस्य प्रथमस्य अपि प्लुतविधानं भवति। ततः परतः श्रा इत्यत्र विद्यमानः यः स्वरः तस्यापि प्लुतविधानं प्रकृते भवति। सम्यक्। ओषावय एवमत्र प्लुतयुक्तम् उच्चारणं कार्यं। समीचीनम्। इति अयं कश्चन विशेषः अत्र भवति। अग्रिमं सूत्रम् अधुना वयं पश्यामः। व्याख्याता इङ्गितं करोति विभाषा पृष्ठप्रतिवचने। मूलं पश्यामश्चेत् सूत्रं भवति विभाषा पृष्ठप्रतिवचने हे हे इति। तत्र विभाषा इति प्रथमान्तं पदं भवति। पृष्ठप्रतिवचने इति सप्तमी विभक्तेः एकवचनान्तं भवति।
हेः इति षष्ठीविभक्तेः एकवचनान्तं भवति। वाक्यस्य टेः प्लुत उदात्तः इत्यतः प्लुतः उदात्तः इति अनुवर्तते। ततः पदस्य इति च अधिकारे वयं प्रकृते स्मः एव। विभाषा हेः प्लुतो भवति इति व्याख्याता कथयति। मूले तु उक्तं किं? प्लुतः तावदेव। सम्यक्। तर्हि तत्र पृष्ठप्रतिवचनं नाम किं? प्रश्नस्य प्रत्युत्तरार्थं यत् प्रयुज्यते वाक्यं तत् पृष्ठप्रतिवचनं भवति। पृष्ठस्य कृते उपयुज्यमानम् उत्तरत्वेन यद् वाक्यं तत् पृष्ठप्रतिवचनं भवति। तत्र प्रयुज्यते यः हि शब्दः तस्य उदात्तविधानं भवति इति अर्थः। समीचीनं, क्षन्तव्यः। तस्य प्लुतविधानं भवति। सः प्लुतः उदात्तः च भवति। वाक्यस्य टेः प्लुत उदात्तः, प्लुतः उदात्तः इत्यपेन वर्तते खलु। अतः उदात्तत्वमपि प्रकृते भवत्येव। किम् उदाहरणम्? अकार्षीः कटम् अकार्षं हि। अत्र वस्तुतः अकार्षीः कटम् इति प्रश्नः वर्तते। किं भोः कटम् अकार्षीः? तत्र इदं वस्तुतः इदं पृष्टं वचनं वर्तते, नाम प्रश्नः अयं वर्तते। अकार्षीः कटं पृष्ठप्रतिवचनम् इदं भवति। अकार्षं हि अपि च विकल्पेन भवति। अकार्षं हि तत्र विकल्पेन पक्षे प्लुतविधानं नापि भवति। अतः अकार्षं हि इति भवति पक्षे। एवं किल इति एतावानेव विशेषः। अग्रे कथयति पृष्ठेति किं कटं करिष्यति हि। अत्र प्रश्नः नास्ति। अत्र सामान्येन कथनमस्ति, आम् एषः कटं करिष्यति इति भावः। कटं करिष्यति हि। हेः किं कटं करोति ननु। कटं करोति ननु प्रश्नः एव, परन्तु प्रकृते हि इति न प्रयुक्तः। अतः कटं करोमि इत्येव उत्तरं भवति। प्लुतप्रसङ्गः एव नास्ति। हि इति यदि नोच्येत तर्हि अत्रापि ननु इत्यत्र विद्यमानस्य उकारस्य प्लुतविधानं स्यात्। अनिष्टं प्रसरेत्, तच्च नापेक्षितं। सम्यक् इति कश्चन अत्रत्यः विशेषः भवति। ततः अग्रे सूत्रं भवति निगृह्या इति। तत्र मूलं पश्यामश्चेत् सूत्रं भवति निगृह्यानुयोगे च इति। अत्र निगृह्य इति अव्ययं भवति। सम्यक्। अनुयोगे इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। च इति तु अव्ययपदं भवति। तत्र वाक्यस्य टेः प्लुत उदात्तः इति अनुवर्तते। विभाषा पृष्ठप्रतिवचने हेः इत्यतः विभाषा इत्यनुवर्तते। पदस्य इति अधिकारः वर्तते। व्याख्याता कथयति निगृह्येति ल्यबन्तं। ततः अग्रे कथयन्नस्ति व्याख्याता। किं कथयति पश्यामः। विभाषा हेः प्लुतो भवति। नैव निगृह्येति ल्यबन्तम्। अग्रे स्वमतात् प्रच्यवनं निग्रहः। एवं खलु। स्वमतात् प्रच्यवनं यद् भवति तद् निग्रहः इत्युच्यते। तस्यैव स्वमतस्य निगृह्य अनुयोगे। एवं किल त्वं एवं किल त्वं निरुपपत्तिकम् आत्थ अर्थात् उक्तवान् एवं रीत्या इति शब्देन प्रतिपादनम् अनुयोगः। तत्र यद्वाक्यं तदाह। अत्र यद्वाक्यमिति नाम निग्रहानुयोगे यद्वाक्यमित्यर्थः। नाम निग्रहस्य अनुयोगार्थं प्रयुज्यते यद्वाक्यं तस्य टेः प्लुतः उदात्तः भवति।
कथयति अद्य अमावस्या इति अमावस्या अस्य इत्येवं क्षन्तव्य अद्य अमावस्या इत्येवं केनचित् प्रतिज्ञातम् अद्य अमावस्यमस्ति भोः अद्य अमावस्या वर्तते तम् उपपत्तिभिः निगृह्य साभ्यसूयम् अनुयुङ्क्ते अद्य अमावस्या इत्यार्थेति तदेव विवृणोति अमावस्या इत्येवम् इत्यादि खलु मूले पश्यन्तु आदौ सूत्रार्थः तु उक्तः एव अत्र यद्वाक्यं तस्य टेः प्लुतः वा इत्यत्र पूर्णविरामः स्थापनीयः वा एतदनन्तरं ततः अद्य अमावस्या अमावस्या इत्येवम् आदिनं युक्त्या स्वमतात् प्रच्याव्य एवम् अनुप्रयुज्यते नाम केनचित् निग्रहः कृतः सम्यक् निग्रहानुयोगे च इति खलु उक्तं नाम निग्रहस्य परिभाषाम् उक्तवान् खलु सरलीकृते स्वमतात् प्रच्यवनं निग्रहः तस्यैव स्वमतस्य एवं किल त्वं निरुपपत्तिकम् आत्थ इति शब्देन प्रतिपादनम् अनुयोगः सः अनुयोगः भवति नाम एवं खलु उक्तवान् त्वं परन्तु तथा नास्ति खलु इति तत्र यद्वाक्यं तदाह अत्र यद्वाक्यमिति निगृह्यानुयोगे यद्वाक्यमित्यर्थः उदाहरणं पुनः पश्यन्तु अद्य अमावास्या इत्यात्था अद्य अमावास्या अस्ति इति उक्तवान् किल अमावास्या इत्येवं वादिनं नाम यः एवं वदति युक्त्या स्वमतात् प्रच्याव्य एवम् अनुप्रयुज्यते नाम एवं नास्ति भोः अद्य अमावास्या तिथिः नास्ति अमावास्या तु परेद्युः वर्तते अतः अपरस्मिन् दिवसे वर्तते इति भावः सः तु दार्ढ्येन प्रतिपादितवान् सः तु निग्रहं कृतवान् अद्य एव अमावास्या इति परन्तु तथा नास्ति खलु इति अतः एतादृश निगृह्यानुयोगे वाक्ये यद्वाक्यं तस्य टेः प्लुतः विकल्पेन उदात्तः भवति अद्य अमावास्या इत्यात्थ इति प्लुताभावोऽपि भवति इति भावः तदेव व्याख्यात्रा उक्तम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रिमं सूत्रं पश्यामः सूत्रं भवति आम्रेडितं भर्त्सने इति आम्रेडितमिति प्रथमाविभक्तेः एकवचनान्तं भवति भर्त्सने इति सप्तमीविभक्तेः एकवचनान्तं भवति तत्र वाक्यस्य टेः प्लुत उदात्तः इत्यतः प्लुत उदात्तः इत्यनुवर्तते पदस्य इति च अधिकारः प्रकृते भवति सम्यक् तत्र कः अर्थः सूत्रस्य इति चेत् कस्यचित् भर्त्सनाप्रसङ्गः यदि वर्तते भर्त्सने इत्युक्तं खलु भर्त्सनार्थं प्रयुक्तः यः आम्रेडितशब्दः तस्य प्लुतः भवति एवं खलु दस्यो घातयिष्यामि त्वां तव मारणं कारयिष्यामि भो दस्यो आर्यः यः भवति तस्य विपरीतः दस्युः पापकर्म धूर्तः अनाचारी पाखण्डमार्गानुगामी वेदविरोधी वेदनाशकः च वेदस्य नाशाय यः चिन्तयति यतदेव एवं खलु इत्यस्ति दस्यो घातयिष्यामि त्वाम् एवं खलु आम्रेडितग्रहणं द्विरुक्तोपलक्षणम् अत्र व्याख्याता किं कथयति तद् पश्यामः वाक्यादेरामन्त्रितस्य इत्यादिना द्विर्वचनं ननु द्विरुक्तसमुदाये
परभागस्य एव प्लुतः प्राप्नोति न तु पूर्वस्य तस्य परमाम्रेडितम् इति परभागस्य एव आम्रेडितसंज्ञाविधानात् इष्यते द्वयोरपि इत्यताः आम्रेडितग्रहणमित्यादि आम्रेडितग्रहणं द्विरुक्तोपलक्षणं नाम द्विरुक्तस्य अत्र उपलक्षणं ग्राहकं भवति इति भावः कथयति द्विरुक्तसमुदाये भागद्वयोपलक्षणमित्यर्थः एतच्चाम्रेडितस्य भर्त्सने वृत्त्यसम्भवात् लभ्यते आम्रेडितस्य भर्त्सने नाम भर्त्सनार्थे आम्रेडितं यद्भवति तस्य वृत्तिः भवति वर्तनं भवति तस्मिन् अर्थे आम्रेडितं प्रयुज्यते अतः तादृशवृत्तिसम्भवात् एतादृशः अर्थः अत्र लभ्यते इति भावः इति कथयति व्याख्याता चौरा इति प्रकृते उदाहरणान्तरमपि प्रयुक्तं वर्तते वस्तुतः अत्र स्वारस्यमेवमस्ति यत्र आम्रेडितसंज्ञा नास्ति परन्तु सामान्येन द्विः उच्चारणं कृतं वर्तते तत्र द्वयस्यापि टेः प्लुतः उदात्तः स्यात् प्लुतविधानं स्यात् तदर्थं प्रकृते तत्र आम्रेडितग्रहणं कृतं वर्तते इति भावः ततः चौर इत्यत्र सामान्येन द्विः यदुक्तं तत्रापि प्लुतविधानं भवतु इति भावः नाम द्विः यदुक्तं वर्तते तत्र पूर्वखण्डे उत्तरखण्डे च उभयत्रापि प्लुतविधानार्थम् आम्रेडितग्रहणम् अत्र कृतं वर्तते तत्र द्विरुक्तोपलक्षणम् इदम् आम्रेडितं भवति इति उच्यते तेन चौर इत्यपि सिद्ध्यति इति भावः व्याख्याता किं कथयति नागेशः किं कथयति पश्यामः आम्रेडितं भर्त्सने कथयति ल्यबन्ते उदाहरणे वाक्यादेरामन्त्रितस्येति द्वित्वं वाक्यस्य टेरिति अधिकारेऽपि अत्र अनन्त्यस्य भवति वाक्यादेः एव पदस्य भर्त्सने द्वित्वविधानात् उपलक्षणमिति तत्रैकैकस्य इत्यनुवृत्त्या पर्यायलाभः इति कथयति नागेशस्य अभिप्रायः वर्तते गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचाम् एवं खलु तत्रैकैकस्य अनुवृत्त्या पर्यायलाभः नाम पूर्वं विद्यमानः यः वर्तते द्विरुक्तौ सत्यां पूर्वखण्डस्य उत्तरखण्डस्य उभयस्यापि द्वित्वं भवति इति भावः सम्यक् विशेषस्तु इतोपि अत्र चिन्तयितुं शक्यः ततः अग्रिमं सूत्रम् इदानीं पठनीयं व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति कथयति अङ्गयुक्तं मूले पश्यामश्चेत् सूत्रं दृश्यते अङ्गयुक्तं तिङाकाङ्क्षम् इत्यस्ति अङ्गयुक्तं प्रथमाविभक्तेः एकवचनान्तमिदं पदं भवति तिङ् इति प्रथमान्तं भवति आकाङ्क्षम् इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति अङ्गयुक्तं तिङ् आकाङ्क्षम् आम्रेडितं भर्त्सने इतः भर्त्सने इत्यनुवर्तते वाक्यस्य टेः प्लुत उदात्तः इत्यतः टेः प्लुत उदात्तः इत्यनुवर्तते पदस्य इति च अधिकारः प्रकृते अन्तर्भवति सम्यक् तत्र सूत्रार्थः द्रष्टव्यः किं कथयति मूले व्याख्याता कथयति आकाङ्क्षतीति आकाङ्क्षं पचाद्यच् नन्दिग्रहि पचादिभ्यो लुणिन्यचः इति आङ्पूर्वकात् काङ्क्षधातोः अच् प्रत्ययः भवति आकाङ्क्षा इति जायते तत्र मूले कथयति खलु अङ्ग इत्यनेन युक्तं तिङन्तं प्लवते तिङन्तमिति आकाङ्क्षं तिङन्तम् इत्यर्थः तिङ् प्रत्ययग्रहणे तदन्ताः ग्राह्याः तिङ् प्रत्ययविशेषस्य समुदायः खलु अतः तिङन्तम् इति अर्थः तत्र लभ्यते एवं खलु तर्हि
तत्र उक्तं प्लवते, प्लवते अर्थात् प्लुतं प्राप्नोति इति भावः। प्लवते इत्यस्य कः अर्थः? प्लुतं प्राप्नोति नाम प्लुतविधानं भवति इति भावः। तदेव उक्तं खलु। तत्र अङ्गशब्दात् आकाङ्क्षम् अङ्गशब्देन युक्तम् आकाङ्क्षं यत् तिङन्तं पदं तस्य प्लुतसंज्ञा भवति इति भावः। तत्र प्लुतविधानं भवति इति भावः। तिङन्तपदस्य प्लुतविधानार्थम् इदं सूत्रं वर्तते इति सूत्रार्थः। उदाहरणं पश्यामः। अङ्गकूजा इदानीं ज्ञास्यसि जाल्म एवं खलु। तर्हि अङ्गशब्दः अमर्षे, अमर्षार्थे अङ्गशब्दः प्रकृते वर्तते। अरे नाम रे दुष्ट नाम कूजा इदानीं ज्ञास्यसि जाल्म। कूजा नाम शब्दं कुरु। इदानीं शब्दम् एतावता यत् कृतवान् अस्ति तस्य इदानीं परिणामं ज्ञास्यसि। जाल्म नाम धूर्त एवं खलु इत्यस्ति। तत्र कथय कूज अव्यक्ते शब्दे लोण्मध्यमपुरुषैकवचनं, लोट्लकारस्य मध्यमपुरुषस्य एकवचनमिदं भवति। ज्ञास्यसि जाल्मेति कूजनफलम् अस्मिन्नेव क्षणे ज्ञास्यसि इत्यर्थः एवं खलु। अतः प्रकृते अङ्ग इत्यनेन युक्तं तिङन्तं प्लवते। तर्हि प्रकृते युक्तं तिङन्तं किं वर्तते? कूजा इति अस्ति। तत्र प्लुतविधानं प्लवते अर्थात् प्लुतविधानं भवति इति भावः। सम्यक्। ततः तिङ् किम् अङ्गदेवदत्तमिथ्या वदसि, अङ्गदेवदत्तमिथ्या वदसि कथयति। अङ्गशब्दः अत्र अनुनये परन्तु तिङन्तं नास्ति। कथयति अङ्गदेवदत्त इत्येकं वाक्यम् एतच्च मिथ्या वदसि, एतच्च मिथ्या वदसि एतदपेक्षते इति अस्ति। अतः प्रकृते तिङन्तं नास्ति इति कृत्वा प्लवप्रसङ्गः नाम प्लुतप्रसङ्गोऽपि नास्ति। आकाङ्क्षं किम् अङ्गपच नैतद् अपरम् आकाङ्क्षति। अपरस्य आकाङ्क्षा प्रकृते नास्ति खलु। अतः प्रकृते आकाङ्क्षाभावे प्लुतः अपि न भवति पच इत्येतस्य। भर्त्सन इत्येव नाम भर्सनार्थे एव भवति। भर्त्सनार्थः यदि नास्ति तर्हि न भवति। अङ्गाधीष्वा भक्तं तव दास्यामि नाम त्वं पठ, तुभ्यम् अहम् अन्नं दास्यामि, सम्यक्तया पठ इति एवं खलु। इति एतेषां प्रत्युदाहरणानां स्वारस्यम् अत्र अवगन्तव्यं, द्रष्टव्यं, चिन्तनीयं च। इदानीम् अग्रिमं सूत्रं वयं पठामः। सूत्रं भवति मूले व्याख्यायाञ्च विचार्यमाणानाम् इति। विचार्यमाणानाम् इति षष्ठीविभक्तेः बहुवचनान्तम् एकमेव पदम् अस्मिन् सूत्रे भवति। गतसूत्रात् साक्षात् अव्यवहितम् अग्रिमम् इदं सूत्रं भवति। प्रकृते वाक्यस्य टेः प्लुतोदात्तः इत्यतः इति अनुवर्तते। तत्र मूले उक्तं वाक्यानां टेः प्लुतः। तर्हि कथं सूत्रार्थ नाम शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। सूत्रार्थसमग्रता कथम् इति चेत् विचार्यमाणानां वाक्यानां टेः प्लुतः भवति इति अर्थः द्रष्टव्यः। विचार्यमाणानि यानि वाक्यानि सन्ति तेषां टेः टिसंज्ञकस्य भागस्य प्लुतविधानं भवति। स च उदात्तः भवति। सः कृतः यः प्लुतः स्वरः भवति सः एवं खलु। तत्र व्याख्याता कथयति कोटिद्वय स्पृग्विज्ञानं विचारः इति कथ्यते। विचार्यमाणस्तज्ञानविषयीभूतः उच्यते। इह तु विचार्यमाणविषयत्वात् वाक्यानि विचार्यमाणानि। सम्यक्। अस्तु। उदाहरणं
तत्र होतव्यं दीक्षितस्य गृहा इ एवं खलु। नाम दीक्षितः यः वर्तते तस्य गृहे यागः अथवा हवनं होमः कर्तव्यः। होतव्यं दीक्षितस्य गृहा। प्रकृते गृहा इत्यत्र कथयति व्याख्याता सप्तमी एकवचनान्तस्य गृहे इत्यस्य एचो प्रगृह्यस्येति प्लुतविकारः। सम्यक्। तत्र विचार्यमाणानाम् इत्यनेन गृहे इति एकारः वर्तते खलु, तेन विचार्यमाणानाम् इत्यनेन सप्तम्यन्तस्य अर्थात् ए इत्यत्र गृहे इत्यत्र विद्यमानस्य ए इत्यस्य प्लुतः भवति। ततः तत्र उक्तम् एचो प्रगृह्यस्येति प्लुतविकारः इति व्याख्याता कथयति खलु। कथं समग्रं सूत्रमिदम्? एचो प्रगृह्यस्य दूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ इति। अत्र एकारः यः अस्ति तत्र एकारे विद्यमानः यः अकारः तस्य प्लुतः भवति। ततः अनन्तरं यः इकारः भवति तस्य पृथक् उच्चारणं भवति। यतः ए इति अ इ अनयोः मेलनेन खलु निर्मीयते। अतः गृहे इत्यत्र गृह एतदनन्तरं यः अकारः तस्य प्लुतश्रवणं भवति। प्लुतदर्शनाय तत्र गृहा इति नाम स्वराक्षरविशेषः उक्तः वर्तते। एवं खलु। अतः वस्तुतः वाक्यम् इदं भवति होतव्यं दीक्षितस्य गृहे इति वाक्यं भवति। परन्तु तत्र ए इत्यत्र विद्यमानः यः अकारः तस्य एव प्लुतः भवति। ततः परतः विद्यमानः इकारः तु तथैव तिष्ठति। एषा व्यवस्था एचो प्रगृह्यस्य दूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ एतेन एषा विशिष्टा व्यवस्था उच्यते। तदिदं सूत्रम् अग्रे पठिष्यते। सम्यक्। एवं खलु। ततः न होतव्यमिति अस्मिन् विषये व्याख्याता किमपि कथयति वा? पूर्वन्तु इति कथयति अग्रे साक्षात्। तच्च अग्रिमं सूत्रं भवति। अस्तु, उदाहरणान्तरं पश्यामः। न होतव्यमिति होतव्यं न होतव्यम् इति विचार्यते एवं खलु। तर्हि विचार्यमाणमेव वाक्यमिदमपि वर्तते। विचार्यमाणपरः अत्र विषयः वर्तते। होतव्यं न होतव्यम् इति विचार्यते। तर्हि एतादृशविचार्यमाणवाक्यस्य टेः प्लुतः होतव्यमिति एवं भवति न वा? अग्रे किं? प्रमाणैर्वस्तुतत्त्वपरीक्षणं विचारः। अयमपि विचार तत्र परिभाषां कथयन् अस्ति ग्रन्थकारः। विविधैः प्रमाणैः कस्यचित् तत्त्वस्य परीक्षणं, तत्रापि वस्तुतत्त्वं यद् वर्तते, वास्तविकं तत्त्वं यद् वर्तते एवं खलु, तस्य विचारः अत्र क्रियते इति भावः। एवं किल? इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता इङ्गितं करोति पूर्वन्तु। मूलं पश्यामश्चेत् पूर्वन्तु भाषायाम् इति भवति सूत्रं। पूर्वम् इति प्रथमान्तं भवति, तु इति अव्ययपदं भवति। भाषायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। विचार्यमाणानाम् इति सूत्रमनुवर्तते। वाक्यस्य टेः प्लुत उदात्तः इत्यतः टेः प्लुत उदात्तः इत्यनुवर्तते। प्लुतः उदात्तः पदस्य इति अधिकारे च वयं स्मः। किमुक्तं? विचार्यमाणानां पूर्वमेव प्लवते। समीचीनं। तत्र
भाषायाम् इत्युक्तं नाम लौकिकप्रयोगविषये विचार्यमाणं यद्वाक्यं तस्य पूर्वपदस्य एव टिसंज्ञकस्य प्लुतविधानं प्लुतः भवति इत्युच्यते। एवं खलु? आम्। तर्हि तत्र व्याख्याता कथयति पूर्वेणैव सिद्धे नियमार्थम् इदं टीविधानं तु पूर्वेणैव कर्तुं शक्यते स्म गतसूत्रेण नियमार्थं तु शब्दस्तु अर्थतः अवधारणार्थ एवं खलु क्व सूत्रे यथैवं विज्ञायते पूर्वमेव प्लुतः इति मैवं विज्ञायि पूर्वं भाषायामेव इति एवं खलु भाषायामेव पूर्वशब्दः तत्र प्लवते अर्थात् प्लुतविधानं तत्र उच्यते इति भावः। उदाहरणे तु शब्दः वितर्के इति उदाहरणं किमस्ति अहिर्नो रज्जुर्नो नाम सर्पः एव रज्जुः एव इति अहिर्नो रज्जुर्नो तर्हि अत्र पूर्ववाक्यं यद् वर्तते अहिर्नु तस्यैव टेः प्लुतः उदात्तः अत्र भवति। अत्र नु इत्यत्र यः उकारः वर्तते तस्य अत्र प्लुतविधानं भवति इति भावः। प्रयोगापेक्षं पूर्वत्वं भाषाग्रहणात् पूर्वयोगश्छन्दसीति ज्ञायते। नाम अत्र प्रथमं वाक्यम् उक्तं खलु प्रयोगापेक्षं पूर्वत्वं प्रयोक्ता यथा प्रयोगं कुर्वन्नस्ति तत्र अयं विषयः भवति यत् कस्य प्लुतविधानं कर्तव्यं तच्च प्रयोगुः विवक्षानुसारं भवति। अहिर्नु अहिर्नु यज्जुर्नु इत्यपि सः वक्तुं शक्नुयात् रज्जुर्नु अहिर्नु इत्यपि सः वक्तुं शक्नुयात्। कथञ्चिदपि यद् भवति तत्र पूर्वभागे विद्यमानं यद् वर्तते तस्य अन्त्यस्य टेः उदात्तविधानं क्षन्तव्यं प्लुतविधानं भवति इति भावः। ततः किमुक्तम् इह भाषाग्रहणात् पूर्वयोगश्छन्दसीति ज्ञायते एवं खलु नाम प्रकृतसूत्रे भाषायाम् इत्युक्तं वर्तते तेन ज्ञायते इतः प्राक्तनः योगः यः वर्तते सः तु छन्दसि अर्थात् वेदे एव भवति इति भावः। समीचीनं स एव अभिप्रायः प्रकृते वर्तते। परन्तु साक्षात् स्पष्टमुक्तम् इह भाषाग्रहणप्रयोगात् पूर्वयोगश्छन्दसि नाम इतः प्राक्तनं यत् सूत्रं वर्तते तत् छन्दसि अर्थात् वेदे भवति इति भावः। इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रं पठामः। सूत्रं भवति व्याख्याता इङ्गितं करोति प्रतिश्रवण मूलं पश्यामश्चेत् प्रतिश्रवणे च इति भवति सूत्रं। प्रतिश्रवणे इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। वाक्यस्य टेः प्लुतोदात्तः इत्यतः इति सूत्रमत्र अनुवर्तते। पूर्वं तु भाषायाम् इत्यतः भाषायाम् इत्यनुवर्तते। प्रतिश्रवणार्थमाह अभ्युपगमे इत्यादि एवं खलु तत्र वाक्यस्य टेः प्लुत अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये च एवं रीत्या सूत्रार्थः कृतः वर्तते। प्रकृते प्रतिश्रवणस्य अर्थत्रयं पर्यायशः लिखितं वर्तते। किं वाक्यस्य टेः प्लुतः इति मूले उक्तं खलु तथा किमुक्तम् अभ्युपगमे प्रतिज्ञाने श्रवणाभिमुख्ये एवं खलु अभ्युपगमः नाम स्वीकारः सम्यक् प्रतिज्ञा प्रतिज्ञानम् अर्थात् प्रतिज्ञा तथा श्रवणं श्रवणाभिमुख्ये च श्रवणम् आभिमुख्यञ्च स्वीकारः प्रतिज्ञाश्रवणाभ्यां यद् आभिमुख्यं वर्तते न स्वीकारः प्रतिज्ञा अपि च श्रवणाय यद् आभिमुख्यं वर्तते एवं खलु एतत् अवस्थात्रये वाक्यस्य टेः प्लुतविधानं भवति इति भावः। व्याख्याता कथयति प्रतिश्रवणार्थमाह अभ्युपगमे इत्यादि अङ्गीकारे इत्यर्थः प्रतिज्ञाने इति अत्र उभयत्रापि गतिसमासः
खलु अभ्युपगमे प्रतिज्ञाने इति प्रायः अर्थद्वयेपि प्रतिपूर्वः शृणोति प्रसिद्धः इति कथयति एवं खलु ततः आभिमुख्ये चेति मूले सूत्रार्थकरणार्थे इदमपि उक्तं खलु श्रवणाभिमुख्ये च अत्र लक्षणेनाभिप्रत्याभिमुख्ये इति अव्ययीभावः एवं खलु इत्यस्ति अस्य सूत्रार्थविचारः कृतः उदाहरणविचारः तु अग्रिमे पाठे अस्माभिः करिष्यते गाम्ये देहि भोः इति इत्यादिकम् अद्यतनपाठः तावदत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्ठूयमानोऽप्यगुणो विभुर्विजयते तरान् मुनित्रयन्नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च अस्माकं क्रमे वैदिकी प्रक्रिया या वर्तते एषा तस्याः अष्टमस्य अध्यायस्य द्वितीय एषः पाठः सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः भवति।